नमस्काराः। आदौ मङ्गलाचरणम्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। नेट् परीक्षायां व्याकरणे समासाः इति एकः अंशः भवति। तस्मादंशात् बहवः प्रश्नाः आगताः वर्तन्ते पूर्वेषु वर्षेषु। तेषु अंशेषु एकम् अंशं वयम् अद्य पठिष्यामः। कः सः अंशः इत्युक्ते, तत्र ईदृशाः प्रश्नाः आगताः वर्तन्ते पूर्वेषु वर्षेषु। के प्रश्नाः नाम कीदृशाः प्रश्नाः इत्युक्ते, तैः एकम् उदाहरणं दीयते, तत्र प्रवृत्तानि सूत्राणि च दीयन्ते, नाम तस्य रूपस्य साधनाय प्रवृत्तानि यानि सूत्राणि तानि अपि दीयन्ते। तेषां सूत्राणां समुचितक्रमचयनम् अस्माभिः कर्तव्यं। तर्हि तत् कथं कर्तव्यम् इत्युक्ते, तत्र कश्चन क्रमः वर्तते। प्रथमतः समासविधायकं सूत्रं भवति, तदुत्तरमेव अस्ति चेत् समासान्तविधायकं सूत्रं भवति। सर्वत्र समासान्तविधायकं सूत्रं भवेत् इति नियमः नास्ति। क्वचित् भवति क्वचित् न भवति, किन्तु समासविधायकं सूत्रं तु सर्वत्र भवति। अतः प्रथमतः समासविधायकं सूत्रं, तदुत्तरम् अस्ति चेत् समासान्तविधायकं सूत्रं, तदुत्तरं कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा, सुपोधातुप्रातिपदिकयोः इति सुप्लुक्, प्रथमानिर्दिष्टं समास उपसर्जनम् इति उपसर्जनसंज्ञा, उपसर्जनं पूर्वम् इति पूर्वनिपातः। तर्हि कृत्तद्धितसमासाश्च सुपोधातुप्रातिपदिकयोः प्रथमानिर्दिष्टं समास उपसर्जनम् उपसर्जनं पूर्वम् इति एतानि चत्वारि सूत्राणि सदा एव एतेन क्रमेण एव भवन्ति। पूर्वं समासविधायकं सूत्रम् उदाहरणानुसारं परिवर्तितं भवति, किन्तु सर्वेषु उदाहरणेषु कृत्तद्धितसमासाश्च सुपोधातुप्रातिपदिकयोः प्रथमानिर्दिष्टं समास उपसर्जनम् उपसर्जनं पूर्वम् इति एतानि चत्वारि सूत्राणि सदैव एतानि एव भवन्ति, एवमेव अनेन क्रमेण एव भवन्ति। अतः क्वचित् नाम प्रश्ने एतानि नाम ईदृशः प्रश्नः यदि परीक्षायाम् आगतः चेत् अस्माभिः किं कर्तव्यम् इत्युक्ते, येभ्यः चतुर्भ्यः सूत्रेभ्यः यत् अन्यत् सूत्रमस्ति तद् समासविधायकं सूत्रं भवति इति प्रथमतः अस्माभिः चिन्तनीयं। तदुत्तरम् अनेन क्रमेण कृत्तद्धितसमासाश्च सुपोधातुप्रातिपदिकयोः प्रथमानिर्दिष्टं समास उपसर्जनम् उपसर्जनं पूर्वम् इति एतेषां चतुर्णां सूत्राणाम् अनेन एव क्रमेण चयनं कर्तव्यं। तर्हि उदाहरणम् एकं पश्यामः। उदाहरणमस्ति अत्र कृष्णश्रितः इति। अत्र कथम् अस्माभिः द्रष्टव्यम् इत्युक्ते, अत्र एव समाधानं दत्तं, समुचितक्रमः दत्तः अत्र एव। तर्हि समासविधायकं सूत्रमस्ति द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति। तर्हि तदतिरिच्य कृत्तद्धितसमासाश्च सुपोधातुप्रातिपदिकयोः प्रथमानिर्दिष्टं समास उपसर्जनम् एवम् उपसर्जनं पूर्वम् इति एतानि चत्वारि सूत्राणि सन्ति। एतानि चत्वारि सूत्राणि कीदृशं भवेयुः इत्युक्ते, अनेन एव क्रमेण भवेयुः। अतः प्रथमं समासविधायकं सूत्रं यदत्र अस्ति द्वितीया श्रितातीतपतिता इति सूत्रं, तदुत्तरं कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा, सुपोधातुप्रातिपदिकयोः इति सुब्लुक्, प्रथमानिर्दिष्टं समास उपसर्जनम् इति उपसर्जनसंज्ञा, उपसर्जनं पूर्वम् इति पूर्वनिपातः। तदुत्तरं सुबुत्पत्तिः केन सूत्रेण इत्युक्ते स्वौजस् इति, एवं ऋत्वं विसर्गः च पुंलिङ्गे भवति। किन्तु पूर्वेषु वर्षेषु कियत्पर्यन्तं प्रक्रिया दत्ता इत्युक्ते,
उपसर्जनं पूर्वम् इत्येतावत्पर्यन्तमेव सूत्राणि नाम प्रवृत्तानि सूत्राणि दत्तानि, तदुत्तरं स्वौजस् इत्यादिकं न दत्तं। तर्हि यदि प्रश्नः आगमिष्यति चेत् परीक्षायाम् अस्माभिः किं चिन्तनीयं? कृत्तद्धित इति सूत्रमारभ्य उपसर्जनं पूर्वमिति सूत्रपर्यन्तं यानि 4 सूत्राणि वर्तन्ते तदतिरिच्य यत् सूत्रं भवति तदेव समासविधायकं सूत्रं, तदेव अस्माभिः क्रमे प्रथमं नाम प्रवृत्तं प्रथमं सूत्रम् इति चिन्तनीयं। तदुत्तरं कृत्तद्धित इति सूत्रादारभ्य उपसर्जनं पूर्वम् इति सूत्रपर्यन्तं तस्मिन्नेव क्रमे, तत्र क्रमपरिवर्तनमेव न भवति, तस्मिन्नेव क्रमे सूत्राणां चयनं कर्तव्यं भवति। तर्हि कृष्णाश्रितः इत्यत्र कथं सूत्राणां प्रवृत्तिः इत्युक्ते द्वितीयाश्रितातीता इति प्रथमं, कृत्तद्धितसमासाश्च इति द्वितीयं, सुपोधातुप्रातिपदिकयोः इति तृतीयं, प्रथमानिर्दिष्टं समास उपसर्जनम् इति चतुर्थम्, उपसर्जनं पूर्वम् इति पञ्चमं। तर्हि एवं क्रमेण एतानि सूत्राणि कृष्णश्रितः इति रूपसाधनाय प्रवृत्तानि वर्तन्ते। तर्हि अभ्यासः अत्र दत्तः वर्तते, नाम पूर्वेषु वर्षेषु प्रश्नपत्राणि यानि सन्ति तेभ्यः एतौ अभ्यासौ आनीतौ। तर्हि अहं प्रार्थये एतयोः अभ्यासयोः अभ्यासं कृत्वा किं समाधानं भवति इति कमेण्ट् रूपेण लिखन्तु इति। तर्हि अद्य एतावत् भवतु। पुनः अग्रिमायां कक्ष्यायां वयं सर्वे मेलिष्यामः। धन्यवादाः।